मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अन्तिमकक्ष्यायां भवतां हार्दं स्वागतम्। अद्य वयम् आत्मनेपदीनां धातूनां लृट् लकारे कीदृशं रूपं भविष्यति इति जानीमः। लट् लकारे इव लृट् लकारे अपि एकारः भवति आत्मनेपदिषु, यथा लभते, वर्तते इत्यादिषु एकारः अस्ति, तथैव लप्स्यते इत्येवम् एकारः भवति एव। स्य श अपि भवति एव। रूपाणि पठन्तु। लट् लकारे भाषते। लृट् लकारे प्रथमपुरुषे भाषिष्यते, भाषिष्यन्ते। उत्तमपुरुषे भाषिष्ये, भाषिष्यामहे। सहते। सहिष्यते, सहिष्यन्ते। सहिष्ये, सहिष्यामहे। स्पर्धते। स्पर्धिष्यते, स्पर्धिष्यन्ते। स्पर्धिष्ये, स्पर्धिष्यामहे। पलायते। पलायिष्यते, पलायिष्यन्ते। पलायिष्ये, पलायिष्यामहे। केषाञ्चित् धातूनां रूपाणि भिन्नप्रकारकाणि भवन्ति। अधोदत्तानां धातूनां रूपाणि विशिष्टानि, यथा रमते, रंस्यते, रंस्यन्ते। रंस्ये, रंस्यामहे। लभते, लप्स्यते, लप्स्यन्ते। लप्स्ये, लप्स्यामहे। विक्रीणीते। विक्रेष्यते, विक्रेष्यन्ते। विक्रेष्ये, विक्रेष्यामहे। खिद्यते। खेत्स्यते, खेत्स्यन्ते। खेत्स्ये, खेत्स्यामहे। अग्रिमः अभ्यासः। आवरणे दत्तस्य क्रियापदस्य उचितेन लृट् लकाररूपेण रिक्तस्थानं पूरयन्तु। यथा अहं, वयं, मोदते। अहं मोदिष्ये, वयं मोदिष्यामहे। सः, ते, विक्रीणीते। सः विक्रेष्यते, ते विक्रेष्यन्ते। ते, वयं, खिद्यते। ते खेत्स्यन्ते, वयं खेत्स्यामहे। सा, अहं, लभते। सा लप्स्यते, अहं लप्स्ये। अहं, ते, रमते। अहं रंस्ये, ते रंस्यन्ते। वयं, अहं, वन्दते। वयं वन्दिष्यामहे, अहं वन्दिष्ये। सेवकः, वयं, सेवते। सेवकः सेविष्यते, वयं सेविष्यामहे। अग्रिमः अभ्यासः। धातोः लृट् लकाररूपम् उपयुज्य कथां पूरयन्तु। श्वः प्रातः सूर्यः प्रकाश। श्वः प्रातः सूर्यः प्रकाशिष्यते। खगाः खाद्यार्थं डै। खगाः खाद्यार्थं डयिष्यन्ते। ते आकाशे एव परस्परं स्पर्ध। ते आकाशे एव परस्परं स्पर्धिष्यन्ते।
तेषां स्पर्धया आकाशः शोभ तेषां स्पर्धया आकाशः शोभिष्यते कृषकाः स्वकार्येषु रम् कृषकाः स्वकार्येषु रम्स्यन्ते वृषभाः अपि स्पन्द् वृषभाः अपि स्पन्दिष्यन्ते वृषभाणां धावनेन भूमिः कम्प् वृषभाणां धावनेन भूमिः कम्पिष्यते तेषां परिश्रमेण सस्यानि वर्ध् तेषां परिश्रमेण सस्यानि वर्धिष्यन्ते गृहज्येष्ठाः समृद्धिं दृष्ट्वा मोद् गृहज्येष्ठाः समृद्धिं दृष्ट्वा मोदिष्यन्ते परिश्रमं कुर्वन्तः फलं लभ् परिश्रमं कुर्वन्तः फलं लप्स्यन्ते अलसाः खिद् अलसाः खेत्स्यन्ते अन्तिमः अभ्यासः प्रदीपः भविष्यत्कालविषये स्वप्नं पश्यति सः तस्य मित्राणि च किं किं करिष्यन्ते इति सः चिन्तयति तानि वाक्यानि पूरयित्वा पुनः लिखन्तु अहम् उद्योगं लभ् अहम् उद्योगं लप्स्ये वार्तया मोद् वार्तया मोदिष्ये ज्येष्ठान् अहं वन्द् ज्येष्ठान् अहं वन्दिष्ये आनन्देन डै च आनन्देन डयिष्ये च वयम् अग्रिमयोजनासु रम् वयम् अग्रिमयोजनासु रंस्यामहे उत्साहेन कथमपि चेष्ट् उत्साहेन कथमपि चेष्टिष्यामहे कोलाहलं कृ कोलाहलं करिष्यामहे कोलाहलेन कुपिता माता तर्जयिष्यते तदा वयं खिद् लज् च कोलाहलेन कुपिता माता तर्जयिष्यते तदा वयं खेत्स्यामहे लज्जिष्यामहे च मातरं क्षमां प्रार्थ मातरं क्षमां प्रार्थयिष्यामहे तस्याः कोपः पला तस्याः कोपः पलायिष्यते तेन वयं मोद् तेन वयं मोदिष्यामहे वयं हसन्मुखतया शोभ वयं हसन्मुखतया शोभिष्यामहे मित्राणि वयं कालबोधिनी पुस्तकस्य सम्यक् अभ्यासं कृतवन्तः भवताम् अभ्यासः यशस्वी भवतु अग्रिमपुस्तकस्य सन्दर्भे वयं पुनः मेलिष्यामः नमो नमः